प्रधानमंत्री नरेन्द्र मोदी चतुर्दशे ब्रिक्स शिखर सम्मेलने सहभागितां कृतवान्। अफ्रीका मध्य एशिया दक्षिण पूर्व एशिया समं भारतस्य विकास सहभागितायां प्रकाशः। बहुपक्षीय प्रणाल्यां परिष्काराय एशिया अफ्रीका लैटिन देशानां च वैश्विक निर्णयेषु सहभागिता सुनिश्चयस्य प्रधानमन्त्रिणा वार्ता कृता। जर्मनी देशे ऐषमः षड्विंशति दिनांके आयोक्ष्यते जी सप्त शिखर सम्मेलनम्। प्रधानमंत्री नरेन्द्र मोदी भागग्रहणार्थं श्वः जर्मनी देशं गमिष्यति। पर्यावरण संरक्षण ऊर्जा आपूर्ति सहितेषु खाद्य सुरक्षा पूर्ति श्रृंखला विषये चर्चा भविष्यति। अद्य प्रधानमंत्री आवास योजना नगरस्य सप्तमी वर्ष पूर्ति अस्ति। योजनायाः अन्तर्गतं एककोटि त्रयोविंशति लक्ष आवासाः स्वीकृताः। एककोटितः अपि अधिक आवासाः निर्माणाधीनाः। तत्रैव एकषष्टितः अपि अधिक आवासाः लाभार्थिभ्यः प्रदत्ताः। पद्मसेतोः सफलतापूर्वकं पूर्णता प्रापणे भारत प्रशासनेन बांग्लादेशाय वर्धापनानि प्रदत्तानि। प्रोक्तं यत् पद्मसेतुः न केवलं अन्तर बांग्लादेश संपर्कं सुष्ठुतरं विधातुं साहाय्यं करिष्यति, अपितु एषः भारतं समेत्य अस्माकं संयुक्त उपक्षेत्र संयोजक व्यवसायान् अपि आवश्यक प्रोत्साहनैः प्रोत्साहयिष्यति। शिवसेना दलेन अजय चौधरी विधायक दलस्य नेतृत्वेन चितः। एकनाथ शिंदे प्रक्रियां असंवैधानिकं प्रोदीरितवान्। प्रोक्तवान् यत् प्रकरणं विरुध्य सः न्यायालयं गमिष्यति। महाराष्ट्र प्रशासनस्य सत्तारक्षणाय मुंबई नगरे मन्त्रणाः। अन्ताराष्ट्रिय ओलम्पिक संघस्य पेरिस ओलम्पिक क्रीडायाः प्राक् अन्ताराष्ट्रिय मुष्टामुष्टि संघम् आलक्ष्य बृहत्तमः पदक्षेपः उत्थापितः। पेरिस ओलम्पिक क्रीडायै मुष्टामुष्टि अर्हतायाः प्रतियोगितायाः च प्रभारी न भविष्यति। आईबीए आईओसी इत्यनेन आईबीए वित्त न्याय प्रणाल्यां प्रश्नाः उत्थापिताः। रणजी चषक द्वन्द्वस्य चतुर्थः दिवसः अद्य। खेलस्य प्रथमे पर्याये मध्यप्रदेशस्य स्थितिः सुदृढतरा। तृतीये दिने खेलस्य समाप्तिं यावत् यश दुबेः निजशतकं पूरयितुं सफलताम् अधिगतवान्। शुभम शर्मा अपि शतकम् अर्जितवान्। अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी चतुर्दश ब्रिक्स शिखर सम्मेलनस्य अंतिम दिनस्य आभासीय प्रारूपे भागं गृहीतवान्। प्रधानमंत्री अफ्रीका मध्य एशिया दक्षिण पूर्व एशिया प्रशांत कैरेबियन क्षेत्रैः सह भारतस्य विकास सहभागिता विषये प्रकाशम् अक्षिपत्। तेन मुक्त समावेशीय नियम आधारित सामुद्रिक स्थानानां कृते ध्यानाकर्षणम् अपि कृतम्। प्रधानमंत्री हिंद महासागर क्षेत्रतः प्रशांत महासागर पर्यन्तं समेषां देशानां संप्रभुतायाः क्षेत्रीया खण्डतायाः च सम्मानस्य विषयम् अपि प्रमुखतया उपस्थापितवान्। एतदेव न अपितु प्रधानमंत्री नरेन्द्र मोदी बहुपक्षीय प्रणाल्यां परिष्कारस्य विषयम् उत्थापयन् एशिया महाद्वीपेन साकं संपूर्ण अफ्रीकायाः लैटिन अमेरिकायाः च वैश्विक निर्णयेषु सहभागितां सुनिश्चिती कर्तुमपि प्रोक्तवान्। अनेन साकमेव प्रधानमंत्री सर्कुलर इकोनॉमी इति अर्थव्यवस्थायाः महत्त्वमपि उल्लेखितवान्। सम्मेलने सहभागिनः अतिथिदेशाः अल्जीरिया अर्जेंटीना कंबोडिया मिस्र इथियोपिया फिजी इंडोनेशिया ईरान कजाकिस्तान मलेशिया सेनेगल थाईलैंड उज्बेकिस्तान चेति सन्ति। इतः पूर्वं द्वाविंशति जून द्वाविंश्यां ब्रिक्स बिजनेस फोरम इति ब्रिक्स वाणिज्य मंचस्य उद्घाटन समारोहे प्रदत्ते मुख्य भाषणे प्रधानमंत्री ब्रिक्स व्यापार परिषदः ब्रिक्स महिला व्यापार संयुतेः च श्लाघां कृतवान्। प्रधानमंत्री नरेन्द्र मोदी जर्मनी चांसलर ओलाफ शोल्स इत्येतस्य निमंत्रणे जी सप्त देशानां शिखर सम्मेलने भागग्रहणार्थं रविवासरे जर्मनी देशस्य श्लास एल्मू इत्यत्र गमिष्यति।
विदेश सचिव विनय मोहन क्वात्रा उक्तवान यत् भारतम अतिरिच्य जर्मनी देशेन अर्जेंटीना इंडोनेशिया सेनेगल दक्षिण अफ्रीका चेति देशाः अपि शिखर सम्मेलनार्थम आमंत्रिताः सन्ति। विदेश सचिव उक्तवान यत् जी सप्त शिखर सम्मेलने सहभाग ग्रहणानन्तरं श्री मोदी जून 28 संयुक्त अरब अमीरात देशं गमिष्यति। विदेश मन्त्रालयः एतदपि उक्तवान यत् जर्मनी यात्रायाः अवसरे प्रधानमन्त्री मोदी सत्रद्वयं सम्बोधयितुं शक्नोति, यस्मिन् पर्यावरण ऊर्जा जलवायु खाद्य सुरक्षा स्वास्थ्य लैंगिक समानता लोकतंत्र सदृशाः विषयाः समाविष्टाः सन्ति। मन्त्रालयस्य अनुसारेण एतस्मात् शिखर सम्मेलनात् पृथगपि प्रधानमन्त्री सम्मेलने समागतानां अन्येषां देशानां नेतृभिः साकं द्विपक्षीयोपवेशनमपि करिष्यति। पौरावास विषयाणां मन्त्रालयेन प्रधानमन्त्री नगरीय आवास योजनायाः सप्तवर्षपूर्त्यवसरे उत्सवं मानयितुं शुक्रवासरे एकः आभासीयः कार्यक्रमः आयोजितः। एषा योजना प्रधानमन्त्रिणा नरेन्द्रमोदिना 15-2000 जून 25 उद्घाटिता आसीत्। अस्य कार्यक्रमस्य अध्यक्षतायां पौरावास विषयाणां मन्त्रालयस्य सचिवः मनोज जोशी उक्तवान् एतस्मिन् मन्त्रालयस्य वरिष्ठाधिकारिणः राज्यानां केन्द्रशासित प्रदेशानां च प्रधानसचिवाः राज्यानां केन्द्रशासित प्रदेशानां च MD इति अधिकारिणः राज्यानां केन्द्रशासित प्रदेशानां च हितधारकाः अपि भागं गृहीतवन्तः। प्रधानमन्त्रिणः सर्वेभ्यः आवासः इति दृष्टिकोणस्य अनुरूपं प्रायः 8.5 लाख कोटि रूप्यकाणां समग्रनिवेशेन साकं पारे लक्षं गृहाणि विनिर्मीय लाभार्थी जनेभ्यः प्रदत्तानि सन्ति। अस्याः योजनायाः अन्तर्गतं निर्माणकार्यस्य कारणेन 49.2 लाख वृत्तेः अवसराः उत्पन्नाः अभवन्। विगत कतिपय वर्षेभ्यः मन्त्रालयद्वारा भारतस्य नगराणां परिदृश्यं परिवर्तयितुं विभिन्न प्राविधिक परिष्कारात्मक उपायाः कृताः सन्ति। बांग्लादेशस्य प्रधानमन्त्री शेख हसीना अद्य पद्मसेतुः उद्घाटनं करिष्यति। भारतस्य प्रशासनेन एतस्याः ऐतिहासिक परियोजनायाः सफलतापूर्वकं पूर्णता प्रापणे बांग्लादेशाय वर्धापनानि प्रदत्तानि। विदेश मन्त्रालयेन एकस्मिन् वक्तव्ये प्रोक्तं यत् पद्मसेतुः न केवलं अन्तर बांग्लादेश सम्पर्कं सुष्ठुतरं विधातुं साहाय्यं करिष्यति, अपि तु एषः भारतं समेत्य अस्माकं संयुक्त उपक्षेत्र संयोजक व्यवसायान् अपि आवश्यक प्रोत्साहनं प्रदास्यति। द्विपक्षीयम् उपक्षेत्रीयं च सम्पर्कम् आधिक्येन वर्धयितुं महत्वपूर्ण भूमिकां निर्वक्ष्यति। भारतस्य जनता पुनरेकवारं बांग्लादेशस्य मुक्तेः 50वें वर्ष ग्रन्थेरवसरे पद्मसेतोः उद्घाटनस्य महत्वपूर्णे काले बांग्लादेशस्य जनेभ्यः वर्धापनानि प्रददाति। महाराष्ट्रे राजनीतिक स्थितिः अस्थिरायते। एतत् प्रकरणं न्यायालयस्य समक्षं नेतुं शक्यते। अत्रान्तरे विधानसभायाः उपाध्यक्षस्य नरहरी जिरवालस्य निर्णयं विरुध्य निर्दलीयं विधायकद्वयं अविश्वासप्रस्तावं प्रस्तुतवत्। सदनस्य नेतृरूपेण एकनाथ शिन्दे इत्येनम् अपाकृत्य अजय चौधरी इत्येतस्य नियुक्तिपूर्वकम् उद्धव समूहद्वारा 16 विधायकानां सदस्यता निरस्तीकरणस्य निवेदने सूचना प्रख्यापयन् निर्णयं विरुध्य निर्दलीय विधायकैः विधानसभा उपाध्यक्षस्य कार्यशैल्यां प्रश्नाः उत्थापिताः सन्ति। अपरत्र शिवसेनादलस्य विद्रोहि विधायकैः 4 दिनानाम् अनन्तरम् अपि अधुना यावत् कश्चित् स्पष्टः निर्णयः नैव स्वीकृतः अस्ति। शिवसेनादलस्य विद्रोहि विधायकाः जून 21 गौहाट्याः 5 तारकाङ्किते रेडिसन ब्लू होटेल मध्ये राज्यस्य पौरप्रकरणानां मन्त्री एकनाथ शिन्दे इत्यस्य नेतृत्वे स्थिताः सन्ति।
प्रधानमंत्री नरेन्द्र मोदी रविवासरे आकाशवाण्याः मन की बात कार्यक्रमस्य नवतितम्यां श्रृंखलायां देशवासिभ्यः सह निज विचारान् विनिमयीकरिष्यति। कार्यक्रमस्य प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु वेब फलकेषु न्यूज ऑन एआईआर इति दूरभाषीय चरिष्णुतन्त्रे च भविष्यति। युगपदेव मन की बात कार्यक्रमः आकाशवाण्याः डीडी न्यूज वाहिन्याः प्रधानमंत्री कार्यालयस्य सूचना प्रसारण मन्त्रालयस्य च यूट्यूब वाहिनीषु अपि साक्षात् प्रसारयिष्यते। मंत्रिमंडलीय नियुक्ति समित्या उत्तर प्रदेश कैडर इत्यस्य एकाशीत्युत्तर एकोनविंशति शततम वर्षस्य आईएएस इति प्राशासनिकाधिकारिणः परमेश्वरन अय्यरस्य नवनियुक्तिः अनुमोदिता अस्ति। एषः नीति आयोगस्य नूतनः मुख्य कार्यकारी अधिकारी भविष्यति। वर्तमानः सीईओ इति मुख्य कार्यकारी अधिकारिणः अमिताभ कांतस्य कार्यकालः सम्पूर्यते। कार्मिक प्रशिक्षण विभागस्य एकस्याः अधिसूचनायाः अनुसारेण अय्यरस्य प्रारम्भिकः कार्यकालः द्विवर्षीयः भविष्यति। इतः पूर्वं परमेश्वरन अय्यरः केन्द्र सर्वकारस्य पेयजल स्वच्छता मन्त्रालयस्य पूर्वसचिवः आसीत्। एतस्य कार्यकाले सर्वकारस्य महत्वाकांक्षी योजना स्वच्छ भारताभियानं प्रारब्धम् आसीत्। अमेरिकायां गर्भपातः साम्प्रतं संवैधानिक अधिकारः न भविष्यति। अमेरिकायाः उच्चतमन्यायालयेन शुक्रवासरे एकस्मिन् ऐतिहासिके निर्णये गर्भपातस्य अधिकारः समाप्तः। उच्चतमन्यायालयेन यत् साम्प्रतं संविधानं गर्भपातस्य अधिकारं न यच्छति। पूर्वं स्थापितः गर्भपातस्य संवैधानिकं संरक्षणं रो बनामा वेड इत्याख्य निर्णयः साम्प्रतं प्रभावी न भविष्यति। अवधेयं यत् रो बनमा वेड निर्णयस्य अनुसारं अमेरिकायां महिलाभ्यः सुरक्षित गर्भपातस्य अधिकारः प्राप्तः आसीत्। उच्चतमन्यायालयस्य निर्णयं विरुध्य अमेरिकायां महत्संख्यायां महिलाः उच्चतमन्यायालयस्य समक्षं प्रदर्शनं समाचरन्ति। तत्रैव प्रकरणे अमेरिका राष्ट्रपतिः जो बाइडेन देशं सम्बोधयिष्यति। बेंगलुरु नगरस्य चिन्नास्वामी स्टेडियम इति क्रीडांगणे मुंबई दलस्य मध्यप्रदेश दलस्य च मध्ये क्रीड्यमानस्य रणजी चषक इत्यस्य द्वन्द्वस्य चतुर्थः दिवसः अस्ति अद्य। चतुर्थे दिने खेलस्य प्रथमे पर्याये मध्यप्रदेशस्य स्थितिः सुदृढतरा अस्ति। तृतीये दिने खेलस्य समाप्तिं यावत् यश दुबेः निज शतकं पूरयितुं सफलताम् अधिगतवान्। तत्रैव शुभम शर्मा अपि नैजं शतकम् अर्जितवान्। तृतीये दिनस्य खेलसमाप्तिं यावत् मध्यप्रदेशदलेन क्रीडकत्रयस्य हानौ अष्टषष्ट्युत्तर त्रिशत धावनाङ्काः समर्जिताः आसन्। अन्ताराष्ट्रिय ओलम्पिक संघस्य पेरिस ओलम्पिक क्रीडायाः प्राक् अन्ताराष्ट्रिय मुष्टामुष्टि संघम् आलक्ष्य बृहत्तमः पदक्षेपः उत्थापितः। पेरिस ओलम्पिक क्रीडायै मुष्टामुष्टि अर्हतायाः प्रतियोगितायाः च प्रभारी न भविष्यति आईबीए। आईओसी इत्यनेन आईबीए वित्त न्याय प्रणाल्यां प्रश्नाः उत्थापिताः। ओलंपिक समितेः पक्षतः प्रोक्तमस्ति यत् आईबीए इत्यस्य प्रस्तावितायै पेरिस योग्यता प्रणाल्यै केनापि आयोजक नगरेण साकं अनुबन्धेषु हस्ताक्षराणि नैव कृतानि सन्ति। प्रियाः दर्शकाः, वैश्विक संस्कृत सूचना ज्ञान विज्ञान संवलितः एतत् क्रमिकः वार्तावली कार्यक्रमः अद्य सायं 6 वादने प्रसारयिष्यते। अस्यैव च पुनः प्रसारणं रविवासरे प्रातः 7:30 वादने भविष्यति। कार्यक्रमम् अवश्यं पश्यन्तु भवन्तः इति निवेद्यते। यद् मे प्रियं भवति तत्र तत्र अहं संस्कृतं द्रष्टुं श्रोतुं वा इच्छामि। यथा यदि किमपि चलच्चित्रमस्ति यद् मे प्रियं तर्हि तत्र अहं संस्कृतं युयुक्षे। अस्तु। वृद्धं वञ्चयित्वा लाभमिच्छसि, श्रेयो न तत्, कृपया देहि मे धनम्। मेरा जूता है जा। एतत् वार्ता संस्करणम्
अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।